नमामि गौरी प्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि नमामि दातारं दीप्सितानं नमामि सोमेशमुमेशमादं नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्यातितं नमामि तं पापहरं नमामि नमामि विश्वस्य हिते रद्द नमामि रूपाणि बहूनि धत्ते यो विश्वभूता सदसत्प्रणेत नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथागतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमे